हरिः ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च इमं देवा असपत्नग्नो सुवध्वं महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्यायेन्द्रसेन्द्रियाय इमम मुख्यपुत्रममुख्यै पुत्रमस्यै विष एखवो मीराजा सोमोऽस्माकं ब्राह्मणानाग्नुराजा ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतममरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्ववन्द्यं निखिलवयहरं पञ्चवक्त्रं त्रिनेत्रं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि चन्दनस्योपरि अक्षरां समर्पयामि कुलायिनी घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित्वारुदरावसवो गृह्णन्त्विमा ब्रह्मपीभिः सौ भगायाश्विनाध्वर्जु सादयतामिहत्वा हरिद्रादि सकल सौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि ऋतुकालोद्भवपुष्पाणि समर्पयामि ओखधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजित्वरिर्विरुधः पारैष्णवाः ऋतुकालोद्भव पुष्पाणि समर्पयामि सायंकाले नैवेद्यः